इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको नवनीत मिश्रः। अग्रे मुख्य वार्ताः। रक्षामंत्री राजनाथ सिंहः पुनरुक्तवान् यत् सशस्त्र सैन्य बलैः नागरिक प्रशासनस्य सर्वा आवश्यकी सहायता कर्तव्या। कोविड महामारीं विरुध्य राष्ट्रं दृढ़ीकर्तुं समुद्र सेतु द्वितीयम् इति अभियानान्तर्गतं भारतीय नौसैन्य बलस्य सप्तपोताः अभिनियोजिताः। रूस देशीय स्पुतनिक वी इति सूच्यौषधस्य प्रथमः क्षेपः गतदिने भारतेन सम्प्राप्तः। अपि च राष्ट्रिय राजधानी क्षेत्रे पूर्णपिधानस्य अवधि एक सप्ताहार्थं विवर्धितः। प्रियाः श्रोतारः, कोविड ऊनविंशति इत्यस्य संक्रमणे वृद्धि पुनः जायते। एतदर्थं निवेद्यते यत् असावधानतायाः आचरणं मा व्यवहरन्तु। सममेव अष्टादश वर्षात् अधिकवयैः सर्वैः जनैः सूच्यौषधं स्वीकरणीयम्। उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विशदीकृत्य। रक्षामंत्री राजनाथ सिंहः पुनरुक्तवान् यत् सशस्त्र सैन्य बलैः नागरिक प्रशासनस्य सर्वा आवश्यकी सहायता कर्तव्या। सममेव रक्षामंत्रिणा रक्षामंत्रालयस्य त्रयाणां सैन्य बलानां च अधिकारिणः निर्दिष्टाः यत् ते विभिन्नानां कृत उपायानां प्रगतेः अपि अवेक्षणं कुर्वन्तु। श्रीमता सिंहेन इमे विचाराः गतदिने सशस्त्र सैन्य बलानां रक्षामंत्रालयस्य च दृश्य श्रव्य माध्यमेन जाते समीक्षोपवेशने प्रकटिताः आसन्। अस्य उपवेशनस्य प्रमुख प्रयोजनं कोविड महामारीं विरुध्य भारतं दृढीकर्तुम् आसीत्। अत्र रक्षामंत्रिणा संसूचितं यत् विशेषैः उपायैः प्रायशः 600 अतिरिक्ताः चिकित्सकाः नियोज्यन्ते। भारतीय नौसैन्य बलैः विभिन्न चिकित्सालयेषु सहायतार्थं युद्धार्थं सज्जीकृताः 200 सहायक परिचारिकाः नियुक्ताः सन्ति। उपवेशने रक्षामंत्री प्रतिपादितवान् यत् DRDO इत्यनेन संघटनेन लखनऊ नगरे 500 शय्यायुतानां क्षमतायाः चिकित्सालयस्य संस्थापना कृता अस्ति, यत् आगामिषु द्वित्रेषु दिनेषु उपयोगार्थं सिद्ध भविष्यति। कोविड महामारीं विरुध्य राष्ट्रं दृढीकर्तुं समुद्र सेतु द्वितीयम् इति अभियानं प्रवर्तते। अस्मिन् अभियाने प्राणवायुयुतानां क्रायोजेनिक धारकान् सम्बद्ध चिकित्सकीय उपकरणानि च भारतम् आनेतुं भारतीय नौसैन्य बलस्य 7 अभिनियोजिताः। एष् पोतेष् INS कोलकाता, कोच्चि, तलवार, तबर, त्रिकण्ड, जलाश्व, ऐरावत च सम्मिलिताः सन्ति। एष् INS तलवार इति पोत 40 मीट्रिक टन परिमितस्य तरल चिकित्सकीय प्राणवायुम् आदाय स्वदेशाय प्रस्थित अस्ति। रूस देशे निर्मितस्य स्पुतनिक वी इति सूच्यौषधस्य प्रथम क्षेप गतदिने सायं हैदराबाद नगरे समवाप्त। प्रथमे क्षेपे 150,000 सूच्यौषधानि भारतेन सम्प्राप्तानि। देशे कोरोना संक्रमणं रोद्धुम् इदं तृतीयं सूच्यौषधम् अस्ति। ध्यातव्यम् अस्ति यत् सद्यः एव भारतस्य औषधि महानियन्त्रकेन अस्य सूच्यौषधस्य आपत्कालिक प्रयोगार्थं स्वीकृतिः प्रदत्ता आसीत्। इदं सूच्यौषधं भारते रूसदेशीय सूच्यौषधस्य भागधारीं संस्थां डॉक्टर रेड्डीज प्रयोगशालां समर्पितम् आसीत्। अस्मिन् अवसरे भारते रूसदेशस्य राजदूतेन निकोले कुराशेव इत्यनेन अपि रूसी सूच्यौषधस्य भारते सम्प्राप्ते हर्षः प्रकटितः अस्ति। गतदिने दिल्ल्याः मुख्यमन्त्रिणा राष्ट्रिय राजधानी क्षेत्रे पूर्णपिधानस्य अवधि एक सप्ताहार्थं विवर्धितः। अवधेयास्पदम् अस्ति यत् अप्रैल मासस्य 29 दिनांके अत्र एक सप्ताहाय पूर्णपिधानं लॉकडाउन इत्यस्य उद्घोषणा कृता आसीत्, यत् कालान्तरं मई मासस्य 3 दिनांक पर्यन्तं विवर्धितम् आसीत्। प्रधानमंत्री कार्यालयेन स्वास्थ्य मंत्रालयं निर्दिष्टं यत् पीएम केयर्स इति कोषेन क्रीताः 150 वेंटिलेटर शय्याः दिल्लीस्थे सरदार पटेल कोविड उपचार केन्द्रे उपलब्धीकुर्युः। अवधेयास्पदम् अस्ति यत् अस्य उपचार केन्द्रस्य संचालनं ITBP इति अर्धसैनिक बल दिल्ली सर्वकारस्य च समवायाभ्यां क्रियते इति वार्ताः।